Namo Ramana to all from the devotees of Ohio Satsang Group. I am Abhilash Mangamuru, coordinating from our center. We are all happy to be part of Bhagavan's 71st Aradhana celebrations. We shall start our offerings by chanting the 6th Sabaka of Uma Sahasram, composed by Kavyakanta Sri Vasishtha Ganapati Muni, Nayana. Children of our group, Ramana Vasini and Ramana Sanat Kumar, will be chanting the 6th Sabakam for us. षष्ठस्तवकः महाभाग्यं मदलेखावृत्तम् हर्तारस्य शिकीर्ते कर्तारो नवभासां भर्तारो मम सन्तु स्कन्दाम्बादरहासाः दिग्वल्लीष्वति शुद्धा कुर्वन्तः कुसुमर्दिं भूयासुस्तव भूत्यै मन्मातु स्मितलेशा एकश्चेत्तव शक्तो ब्रह्माण्डस्य भवाय भर्गप्रेयसि हासः किं स्तोत्रं तव भूयः उद्याने वियदाख्ये काली त्वां विहरन्ति गोलैः कन्दुककल्पैः अल्पावाक्यमुमाति खां क्रीडा भवनं ते कः कार्यालय एषः पृथ्वीयं बहुलात्मा मातर्भोजनशाला बुद्धीनामसि धात्री सिद्धीनामसि नेत्री वीर्यानामसि हेति कार्याणामसि धात्री विद्यानामसि भावो विद्यानामसि भावः देवानामसि लीला दैत्यानामसि हेला गन्त्रूणामसि चेष्टा सानूनामसि निष्ठा लोकानामसि मूलम् लोकादेरसि जालम् देवी व्यापकतेजः शक्तिस्तत्त्वविचारे अत्यन्तं सुकुमारी नारीमूर्तिविचारे त्वज्ज्योतिर्महतोऽस्मादाकाशादपि भूयः तत्सर्वं विनयन्ति वन्मङ्गी क्वनु नारी देवेन्द्राय विभुत्वम् सूर्यायोत्सहस्रम् ऊष्मानं दहनाय ज्योत्स्नामोषधिराजे वातायामितवीर्यम् विस्तारं गगनाय सान्द्रत्वं वसुधायै तोयाया द्रवभावम् माहाभाग्यमपारम् कोटिभ्यो विबुधानाम् चित्राः काश्चन सिद्धिर्लक्षेभ्यो मनुजानाम् स्थानुभ्यो धृतिशक्तिम् गन्धृभ्यो गतिशक्तिम् कस्मात् छिन्निजकोशा एका देवी ददाना आश्चर्यं विददाना सर्वं वस्तु ददाना हम तत्त्वं मम माताः काचित् कोमलगात्री श्रोणीभारनतायाम् काश्यां चित्तनुगात्र्याम् ईदृक्षा यदि शक्तिः कावेतो ननु माया रूपं ते तनुगात्रम् वाणी ते मृदुनादा चापं ते मधुरेक्षु पाणिस्ते सुकुमारः लोले लोचनयुग्मे भीरुत्वं प्रकटं ते ब्रह्माण्डं त्वदधीनं श्रद्धत्तामिह को वा भ्रूभङ्गं कुरुषे चेत् मुग्धे गौरीमुखाब्जे भूतान्यत्यै दिव्या तेजेरन्नपितारः शुद्धं तेश्वरि शम्भो इच्छच्चेतव कापि
घोरोऽग्निस्तृणगर्भः घोराग्नेरपि शैत्यम् दाशुम् विश्वमपारम् भारस्तेदयितस्य कर्तुम् कार्यमशेषः श्रीमातस्तव भारः साक्षी केवलपुरुषः कर्तुम् भर्तुमनाहो कर्तुम् वाखिलवम्बा त्वम् साक्षादृतदीक्षा कारम् कारमुनेयः ब्रह्माण्डानि विहंसि तन्मन्ये सुरमाणि बालैवाम्ब सदा त्वम् लीलो जीवितकामे रामे शङ्करशक्ते त्वत्पादार्चनशक्तम् भक्तम् माम् गुरुशक्तम् एताः पावनगङ्गा सर्वेषा प्रमदेते हैरम्भ्यो मदलेकः सन्तोषाय भवन्तु इति श्रीभगवन्महर्षि रमणान्ते वासिनो वासिष्ठस्य नारसिंहसूनो गणपतेः कृतमासहस्रे षष्ठस्तवकः. As part of Sri Ramanavami celebrations, a kid from our center, Ishwar Kashyap, will render a bhajan on Sri Rama, followed by a bhajan on Sri Krishna by Srimati Lakshmi Kanuri. राम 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 नाम तारकम् राम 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 नाम तारकम् रामकृष्ण वासुदेव भक्ति मुक्तिदायकम् रामकृष्ण वासुदेव भक्ति मुक्तिदायकम् जानकी मनोहरम् सर्वलोकनायकं जानकी मनोहरं सर्वलोकनायकं शङ्करादिसेव्यमान पुण्यनाम कीर्तनं शङ्करादिसेव्यमान पुण्यनाम कीर्तनं राम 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 नाम तारकम् रामकृष्ण वासुदेव भक्ति मुक्तिदायकम् रामकृष्ण वासुदेव भक्ति मुक्तिदायकम् वीरसूरवन्दितं रावणादिनाशकं वीरसूरवन्दितं रावणादिनाशकम् आञ्जनेय जीवनाम राजमन्त्ररूपकम् आञ्जनेय जीवनाम राजमन्त्ररूपकम् राम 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 नाम तारकम् रामकृष्ण वासुदेव भक्ति मुक्तिदायकम् रामकृष्ण वासुदेव भक्ति मुक्तिदायकम्. नमो रमण. अच्युतं केशवं कृष्णदामोदरम् अच्युतं केशवं कृष्णदामोदरम् रामनारायणं जानकीवल्लभम् रामनारायणं जानकीवल्लभम् अच्युतं केशवं कृष्णदामोदरम् रामनारायणं जानकीवल्लभम् कौन कहते हैं भगवान खाते नहीं कौन कहते हैं भगवान खाते नहीं बेर से बरी की जैसे खिलाते नहीं बेर से बरी की जैसे खिलाते नहीं अच्युतं केशवं कृष्णदामोदरम् रामनारायणं जानकीवल्लभम् कौन कहते हैं भगवान आते नहीं कौन कहते हैं भगवान आते नहीं
तुम मीरा की जैसे बुलाते नहीं, तुम मीरा की जैसे बुलाते नहीं। अच्युतं केशवं कृष्ण दामोदरं रामनारायणं जानकी वल्लभम्। कौन कहते हैं भगवान सोते नहीं, कौन कहते हैं भगवान सोते नहीं। माँ यशोदा की जैसे सुलाते नहीं, माँ यशोदा की जैसे सुलाते नहीं। अच्युतं केशवं कृष्ण दामोदरं रामनारायणं जानकी वल्लभम्। कौन कहते हैं भगवान नाचते नहीं, कौन कहते हैं भगवान नाचते नहीं। गोपियों की तरह तुम नचाते नहीं, गोपियों की तरह तुम नचाते नहीं। अच्युतं केशवं कृष्ण दामोदरं रामनारायणं जानकी वल्लभम्। याद आएंगे उनको कभी ना कभी, याद आएंगे उनको कभी ना कभी। कृष्ण दर्शन तो देंगे कभी ना कभी, कृष्ण दर्शन तो देंगे कभी ना कभी। अच्युतं केशवं कृष्ण दामोदरं रामनारायणं जानकी वल्लभं, रामनारायणं जानकी वल्लभम्। In the year 1917, after Naina completed composing Sri Ramana Gita, Sarvepalli Narasimha Swami Pranavananda, a disciple of Naina and ardent devotee of Bhagavan, who was present then, requested Naina to compose a song on Guru. On this request, Naina immediately composed Guru Geetam. Now, Srimati Vasanta Malavika will be chanting Guru Geetam. श्री गुरुगीतम्। अव्यक्ताद्यत एतद्व्यक्तं जातमशेषं, यद्दत्ते तदजस्रं यत्रान्ते लयमेति। आधारे खलु यस्मिन् गोलानां सहलक्षैः, ब्रह्माण्डं प्रतितिष्ठत् एतन्निस्तुलसत्त्वे। सूर्यादिग्रहभानां यन्मूलं घनतेजः, यद्ब्रह्मादिसुराणां शक्यै शक्तिरुताहो। ज्ञात्वा तत्त्वमसङ्गाभासा यस्य रमं ते, यज्जालेन समस्ते द्वैते क्षाल्पमतीनां। यद्ध्यानेन भवन्ति स्वात्मानन्दनिमग्नाः, यन्निष्ठा खलु मुक्तिर्यच्छन्दोऽपि तदर्थः। तद्ब्रह्म प्रणवाख्यं चित्ते ध्यानकृते मे, अश्रान्तं रमणाख्यां बिभ्रद्भातुमदिष्टाम्। आधारे धृतमूलं हार्दाब्जे कृतवासं, शीर्षाब्जाय वहद्यत्पश्चादिन्द्रियशक्त्यै। दृष्ट्यां तत्र पराच्यां यद्देह भ्रमकारी,
आवृत्तं तु पुनर्यत् स्वात्मैक्यानुभवाय पश्यद्वा विषयौघं विश्रान्तं यतुताहो मुक्त्यै संस्थितमन्तर्वृत्त्यैक्यानुभवेन आत्मज्योतिरिदं मे बिभ्राणं रमणाख्याम् अश्रान्तं स्फुरतात शुद्धं हार्दसरोजे यद्दीपाद्रमणाख्यात् व्याप्तं गाणपतीषु वाणीभित्तिषु धत्ते गीताचित्रविलासम् यद्दन्ति च विजालैः अज्ञानां तिमिराणि तत्तत्त्वं स्फुरतान्नस्तारध्यानसमाधौ यातायातविहारैः आधारेषु च शीर्षे संचारं विदधानं किं चाशेषविसारी आलम्बेन विहीनं व्योमाभं परिपूर्णं निःशब्दं गुरुरूपं तद्ब्रह्म स्फुरतान्मे ज्ञानं भाति परोक्षं यत्तत्त्वश्रवणेन यत्साङ्गत्यविशेषो हेतुः स्यादपरोक्षे यच्चिन्ता स्थिरमुख्यै ब्रह्मैतद्रमणाख्यं मामावृत्य समं तात् आनन्दे निदधातु तारानन्दनियुक्तः प्रीत्या तस्य मतेन आधादीप्तगभीरं वासिष्ठो गुरुगीतम् तारानन्दनियुक्तः प्रीत्या तस्य मतेन आधादीप्तगभीरं वासिष्ठो गुरुगीतम् तारानन्दनियुक्तः प्रीत्या तस्य मतेन आधादीप्तगभीरं वासिष्ठो गुरुगीतम्. Padaiveedu is located between Velur and Tiruvannamalai. Nayana in Padaiveedu composed a slokam for each round around the temple of goddess Renuka and immediately penned these slokams, these 27 slokams as Renuka Geetam. Later, Nayana used to suggest to his disciples and his family whenever they had any issues in the family, like any diseases or any calamities happening, he used to tell them to recite Renuka Geetam and get rid of those issues going around. Now, in the current pandemic situation, we thought by the grace of Bhagavan and Nayana, we will render Renuka Geetam and get protection to the whole universe from this pandemic, and we all be safe and secure. Now we will chant Renuka Geetam. Surasiraschara charana Renuka Jagadadishwari Jayati Renuka Devata Shiro Deshalalitam Renuka Padam Dishatu me mudam Kundalipuri Mandanam Mahaha Kimapi bhasatam mama sada hridi
मस्तकैतवं वस्तु शाश्वतम् अस्ति मे सदा शस्तदं हृदि आदिनारिते पादपङ्कजं स्फुरतु मे मनः सरसिजे सदा केवलं पदो सेवकोऽस्मि ते वेद्मि नेतर वेदसन्नुते हृदयते नुनः समुचितो नुना परिचयोऽम्बिका पादरेणुना पाहि मुं च वा पादपङ्कजं त्रिदशसन्नुते न त्यजामि ते चरणमम्बते योनिषेवते पुनरयं कुचौ उदयति किं कृति अहरहोम्बते रहसि चिन्तया धन्यतां गतो नान्यदर्धये स्मरजितो यथा शिरसि जाह्नवी जननि रेणुके मनसि ते कृपा अम्ब पाहि मां दम्बतापसी पादकं जयोरादिकिंकरं पुत्रमात्मनः पुण्यकीर्तने बहुकृपे कुतो मामुपेक्षसे अम्ब संस्तुते जम्भवैरिणा पाहि मामिमं मग्नमापदि तत्त्ववादिनः सत्त्वशालिनी त्वामजे विदुः सत्त्वरूपिणीं त्वां प्रचक्षते सदयवीक्षते वेदवेदिनो मोदरूपिणीं संविदं विदुः स्वामिदं प्रसु परमयोगिनः परमदेवते जननि कुण्डली पुरनिवासिनी परशुरामवत् पश्चमामिमं तनयरोदनं श्रवणशालिनी शृणुसुरार्चिते यदि दया हृदि याच्चकस्सुतो भजनमीप्सितं तदपि दुर्लभं किमिदमम्बिके मास्तु वेतनं छिन्नमस्तके भजनमेव ते याच्यते मया तरलतारया जलजदीर्घया सानुकम्पया शीतपातया केवलं दृशा पश्य रेणुके तेन मे शुभं न च तवाशुभं किं करी भवत् सुरविलासिनी जयति कुण्डली नगरवासिनी मधुरमम्बते चरणपङ्कजं तत्र यत्र त्रैः सद्यतेऽखिलं चरणमम्बते चरतु मे हृदि इयमनामये प्रार्थना मम भुजगकङ्कण प्रभृति संस्तुते भुजभुवामरे जननि पाहि मां कुण्डलीपुरी मण्डनायिता गणपतिस्तुता जयति रेणुका कुण्डलीपुरी मण्डनायिता गणपतिस्तुता जयति रेणुका कुण्डलीपुरी मण्डनायिता गणपतिस्तुता जयति रेणुका. We will contemplate on the Upadesha of Sri Bhagavan to Sri Kapali Shastri for the questions posed by Kapali Shastri to Bhagavan on various occasions. These were compiled by our satsang group devotees, and now we will all contemplate on those Upadesha. Question. Bhagwan,
If I go on rejecting thoughts, can I call it vichara? Bhagwan replied, it may be a stepping stone, but really, vichara begins when you cling to yourself and are already off the mental movement and the thought wave. Question. Bhagwan, you have always laid great stress on silence. What is it exactly? Bhagwan replied, yes, I have, but silence does not mean negation of activity or stagnant inertness. It is not mere negation of thoughts, but something more positive than you can imagine. It is supreme peace, Maunam, immutable like a rock that supports all your activities and movements. Question. Bhagwan, you often said that one must reject thoughts when he begins the quest, but the thoughts are endless. Bhagwan replied, no, cling to one thought, the I thought. Thereby, the other thoughts get rejected. If you make a stern effort, you will soon find that you are into your inner self, where no effort is necessary. Question. Bhagwan, what is true devotion? Bhagwan replied, whatever I do or consider myself doing is really the Lord's doing. Nothing belongs to me. I am here for the service of the Lord. This spirit of service, Arul Uruvam, is really devotion supreme. Question. Bhagwan, you often said that what is there without yourself? This is really baffling. The world was there before my birth and will be there after my death. Bhagwan replied, you must know that by the self, the body, subtle or gross, was not meant. Besides, the idea is put to you that if you know the self, in which all ideas move, you can realize the truth. And the self is waiting there to take you in, and then everything is done by something else. Question. Bhagwan, when you say know yourself, what do you mean? Bhagwan replied, what you call yourself is not the real self. It's neither born or dies. Between self and the body, there is born something called ahamkara, the ego self, which is different from the ever-conscious self and unconscious matter. This ego self partakes of the character of self and the body. Bhagwan continued, hence, know yourself is meant for the ego self. The ego self tries to know itself. The moment ego self tries to know itself, it changes its character and begins to partake less in matter, body or jada, more and more of consciousness of self, the Atma. With this offering to Sri Bhagavan, now we request Michigan Satsang Group to continue the celebration of Bhagavan's online Aradhana celebrations.
नमो रमण।